गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। विमलपटी कमलकुटी पुस्तकरुद्राक्षशस्तहस्तपुटी कामाक्षि पक्ष्मलाक्षी कलितविपञ्ची विभासि वैरिञ्ची। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत् तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। सर्वेभ्यो नमः। अद्य वयं योगदर्शनस्य विषये कञ्चन संग्रहं परिचयं कर्तुं प्रयत्नं कुर्मः। इदं योगदर्शनं परमेश्वरस्य प्रथमावतारभूतात् हिरण्यगर्भात् लोके प्रख्यातं हिरण्यगर्भेण वा आदौ उपदिष्टम् इति स्मर्यते। तदनु बहवः अस्य दर्शनस्य अनूपदेष्टारः संवृत्ताः। तेषु याज्ञवल्क्यः महर्षिः वा अन्यो वा बहवः उपदेष्टारः आसन्। इदानीन्तने काले तु पतञ्जलिः महर्षिः भगवान् अस्य दर्शनस्य उपदेष्टा उपलभ्यते। अस्माकं दौर्भाग्यवशात् अस्मिन् योगदर्शने अन्येषां महर्षीणां वा अन्येषां महतां वा ग्रन्थाः इदानीं नोपलभ्यमानाः सन्ति। एवं केवलं महर्षेः पतञ्जलेः केवलं सूत्रग्रन्थः उपलभ्यते। तस्य व्याख्याग्रन्थाः बहवः उपलभ्यन्ते। तदनुसारिणः केचन ग्रन्थाः उपलभ्यन्ते इति विशेषः। इदञ्च योगदर्शनं श्रौतम् इति प्रतिज्ञातुमेव शक्यते। केवलम् आस्तिकदर्शनेषु अन्यतमं दर्शनम् इति नास्ति, अपि तु श्रुतौ एव अस्य मूलानि उपलभ्यन्ते इति वयं वक्तुं शक्नुमः दृढम्। श्वेताश्वतरोपनिषदि, कठोपनिषदि एवम् अन्येष्वपि ग्रन्थभागेषु तत्र तत्र योगदर्शनप्रमेयाणां कश्चित् उल्लेखः उपलब्धुं शक्यते। कठोपनिषदि तु प्रत्यक्षमेव तां योगमिति मन्यन्ते स्थिराम् इन्द्रियधारणाम् इति योगशब्देनैव इन्द्रियधारणायाः उल्लेखः कृतः अस्ति। त्र्यन्नतं स्थाप्य समं शरीरम् इत्यादि ग्रन्थभागे च अन्यत्र योगस्य साधनस्य कस्यचित् उल्लेखः कृतः अस्ति। अतः बहुषु विप्रकीर्णेषु स्थलेषु योगसाधनानाम् उपदेशः कृतः लक्ष्यते। अतः इदं श्रुतितः एव अस्माभिः अवगतम् इति शक्यते वक्तुम्। अत एव हिरण्यगर्भेण उपदिष्टम् इत्यत्र नास्ति संशयलेशः इति वक्तुं शक्यते। इदं महर्षिणा भगवता पतञ्जलिना अथ योगानुशासनम् इति अस्य दर्शनस्य प्रारम्भः कृतः अस्ति। तत्र योगानुशासनम् इत्यत्र अनुशासनपदेन पूर्वेषाम् आचार्याणां शासनम् अनु इदं शासनम् इत्यर्थः लभ्यते। अतः पूर्वाचार्यैः उपदिष्टः पन्थाः एव अत्र अस्माभिः अनुस्रियते, न तु नूतनः पन्थाः इति स्पष्टम् अवगन्तुं शक्यते। तत्र योगशब्दः कथं निष्पन्नः इत्यत्र अस्ति बहुधा मतिः। योगशब्दस्य च युज इत्यस्मात् धातोः निष्पत्तिः वक्तुं शक्यते। युज समाधौ इत्यस्मात् धातोरपि व्युत्पत्तिः वक्तुं शक्यते। अत्र युजिर्योगे इत्यस्मात् धातोः व्युत्पत्त्यपेक्षया युजसमाधौ इति धातोः व्युत्पत्तिः उत्कृष्टा इति बहवः आचार्याः मन्यन्ते। अस्य च एवं निष्पन्नस्य योगशब्दस्य समाधिः इत्यर्थः
तत्रापि चित्तवृत्तिनिरोधः इत्यर्थः मुख्यः अर्थः इत्यपि बहवः व्याचक्षते। अतः योगशब्दस्य चित्तवृत्तिनिरोधः इति अर्थः ग्रहीतुं युक्तः इति प्रतिभाति। चित्तवृत्तिनिरोधः योगः इत्यत्र सूत्रकारः स्वयमेव योगश्चित्तवृत्तिनिरोधः इति आह। अतः तस्य योगशब्दार्थः एवं योगलक्षणम् इत्युभयम् अपि एकमेव इत्यभिप्रेतम् अस्माभिः ज्ञातुं शक्यते। किमर्थं चित्तवृत्तिनिरोधः योगः इति प्रारम्भः कृतः इति महती एका चिन्ता। तस्यां चिन्तायाम् एवम् अत्र अस्माभिः अवगन्तव्यम्। एतेषां चित्तम् अथवा बुद्धिः अथवा विज्ञानं मनः अन्तःकरणम् इत्यादि शब्दैः वाच्यम् इदं सर्वानर्थबीजम्। चित्तमेव सर्वेषाम् अनर्थानां मूलम्। चित्तञ्च केवलं स्थितम् अनर्थानां मूलं न भवति, अपि तु परिणतं वृत्त्याकारेण परिणतं अनर्थानां मूलं भवति। परिणामः नाम मृदः घटाकारेण परिणामः इव, क्षीरस्य दध्याकारेण परिणामः इव कश्चित् विशेषः चित्तस्य वृत्त्याख्यः जायते। सः जायमानः वृत्त्याख्यः परिणामविशेषः अनर्थाय कल्पते इति अस्माभिरवगन्तुं शक्यते। इदञ्च वृत्त्याकारेण परिणतं चित्तं चतुर्धा विभक्तुं शक्यते। क्षिप्तं, मूढं, विक्षिप्तम्, एकाग्रम् इति। क्षिप्तं नाम विषयेषु क्षिप्यमानं, विषयविषयकम् इत्यर्थः। लौकिकानां विषयाणाम् अत्र विषयता भवति। लौकिकविषयाः यस्मिन् चित्तपरिणामे विषयाः तत् चित्तं क्षिप्तम् इति कथ्यते। अथ च मूढम्, इदं च मूढं निद्रासक्तं, निद्रावृत्तिमत्। तृतीयञ्च विक्षिप्तं। क्षिप्तम् इति तु चित्तम् अस्थिरं भवति। इदं तु विक्षिप्तं कदाचित् स्थिरं कदाचित् अस्थिरं च भवति। अथ च एकाग्रम्। एकाग्रम् अस्य अर्थः अस्माभिः सम्यक् ज्ञायते। एकतानम् इति व्याचक्षते। यस्य विषयः एकः एव भवति। चित्तस्य च महान् दोषः अनेकाग्रता इति वयं सर्वे अनुभवामः। तद्दोषरहितम् एकाग्रम्। इदं चतुर्विधमपि चित्तम् अनर्थायैव भवति इति वदन्ति। तत्रापि एकाग्रम् इति यच्चित्तमस्ति तत् उभयतः भवेत्। कदाचित् अनर्थाय भवेत्, कदाचित् समीचीनाय अर्थाय अपि भवेत्। इदं सर्वं यस्मात् अनर्थाय भवति, अयमेव संसारः इति यस्मात् उच्यते, तस्मात् अस्य चित्तस्य निरोधः अवश्यं कर्तव्यः। यावत्पर्यन्तम् इदं चित्तं चलदेव अस्ति तावत्पर्यन्तम् अस्य दुःखकारणत्वं न विहन्यते इति कृत्वा अस्य निरोधः कर्तव्यः। तत् निरुद्धं चित्तं यदा भवति तत् निःश्रेयसाय कल्पते। निःश्रेयसाय परमपुरुषार्थाय इति वा अथवा उन्नताय पुरुषार्थाय कल्पते इति वक्तुं वयं शक्नुमः। किमर्थमेवं रीत्या निरुद्धम् अनिरुद्धम् इति प्रभेदं कृत्वा अनिरुद्धमेव संसाराय भवति, निरुद्धं निःश्रेयसाय भवति इति वक्तुं प्रयत्नः क्रियते इति चेत् इदमेकं पूर्वमस्माभिः द्रष्टव्यं। दर्शनेषु द्वन्द्वविभागः कश्चित् अस्ति। यथा वयं न्यायवैशेषिकौ, सांख्ययोगौ, पूर्वोत्तरमीमांसे इति विभागं कुर्मः। किमर्थमेवं विभागं कुर्मः इति चेत्
एकैकस्य द्वन्द्वस्य परस्परसम्बन्धः कश्चित् भवति। यथा न्यायवैशेषिकयोः कश्चित् पारस्परिकः सम्बन्धः अस्ति। वैशेषिकैः उपदिष्टाः केचन प्रमेयाः नैयायिकैः गृह्यन्ते, नैयायिकैः उपदिश्यमानाः केचन पन्थानः वैशेषिकैः परिगृह्यन्ते इति परस्परं सम्बन्धः कश्चित् अस्ति। एवं साङ्ख्ययोगयोरपि पारस्परिकः सम्बन्धः अस्ति। साङ्ख्यैः ये पदार्थाः निरूपिताः ते पदार्थाः प्रायः न सर्वे न न्यूनमपि प्रायः सर्वे अपि पदार्थाः वैशेषिकैरपि गृह्यन्ते। अतः एतेषां साङ्ख्यसिद्धान्तपरिचयः अपि अस्ति। साङ्ख्यसिद्धान्ते च चित्तम् अथवा अन्तःकरणं बुद्धिः विज्ञानम् इति त्रिगुणात्मकम् उक्तं, त्रिगुणात्मकप्रधानपरिणामरूपत्वात् इति। अतः त्रिगुणात्मकस्य प्रधानस्य परिणामभूतम् इदं चित्तं त्रिगुणात्मकं भवति इति साङ्ख्यसिद्धान्तः अस्ति। अयं त्रैगुण्यसिद्धान्तः यौगिकैरपि अङ्गीक्रियते, यौगिकैः तथैव अनुमोद्यते, तथैव च व्यवह्रियते। अतः एते अपि चित्तं त्रिगुणम् इति अङ्गीकुर्वन्ति। यदा च चित्तं त्रिगुणं तदा सत्वं रजः तमः इति गुणत्रयस्य यत् फलं तत् फलं चित्तेन अवश्यं लम्भनीयम्। यथा सत्वगुणस्य फलमस्ति प्रख्यापनं, प्रख्यापनं नाम विषयस्य प्रकाशनं, तत् फलं चित्तेन अवश्यं भविष्यति। एवं यदा सत्वगुणस्य एकः गुणः आगतः, एकः फलविशेषः आगतः, तदा तदनुसारी अन्योपि फलविशेषः अवश्यम् उपतिष्ठते। स च भवति प्रीत्यादिः। यथा सत्वगुणस्य सुखं प्रीतिः इत्यादयः फलविशेषाः सन्ति, तथैव चित्तस्यापि तत्परिणामभूतस्य सन्ति। एवं रजः प्रवृत्तिशीलम् इति वयं जानीमः। यस्मादिदं त्रिगुणं चित्तं तस्मात् रजोगुणस्य फलं प्रवृत्तिरपि अस्मिन् चित्ते अस्ति। यदा च प्रवृत्तिशीलता इति रजोगुणः अस्ति तदा तदनुसारी फलविशेषः दुःखादिः अवश्यं भवति। दुःखं, परितापः, शोकः इत्यादि फलविशेषाः अवश्यम् अत्र सङ्क्रामन्ति। एवं तमः तृतीयम् अस्ति, गुणत्वेन परिकल्पितं साङ्ख्यैः। तस्य यस्मात् सम्बन्धः अस्ति तस्मात् आवरणम् इत्यादिः अवश्यम् अत्र भवति। यदा च आवरणं भवति तदा अवश्यं स्थितिः, एकस्मिन् विषये स्थितिर्वा अथवा विषयान्तरसञ्चारराहित्यम्, एकाग्रता नास्ति इयम्, अपि तु आलस्यप्रयुक्ता स्थितिः इयं स्थितिः भवति। एवं स्थितिः भवति चेत् अवश्यं दैन्यादिकम् अथवा आवरणादिकम् अवश्यं तमोगुणस्य फलं भवति। एवं गुणत्रयस्यापि अत्र फलं यस्मात् द्रष्टुं शक्यते तस्मात् गुणत्रयस्य फलभूतः संसारोऽपि अनेन चित्तेन भवति इति स्थिरं वक्तुं शक्यते। अतः यावत्पर्यन्तं चित्तं परिणामशीलं, यावत्पर्यन्तं चित्तस्य वृत्तयः अवश्यं भवन्ति तावत्पर्यन्तम् अवश्यमेव संसारः भविष्यति। अतः अत्र चित्तेन परिणतेन संसारो भवति इत्यत्र नास्ति सन्देहः। अतः अवश्यमेव चित्तस्य निरोधः कर्तव्यः। तस्य निरोधः यदा क्रियते, यदा तत् निरुद्धं चित्तं भवति, तदा एव अस्य निःश्रेयसं पुरुषस्य भविष्यति इति ज्ञातुं शक्यते। अतः चित्तवृत्तिनिरोधार्थं किं कर्तव्यं? कः तत्र उपायः? कः तत्र साक्षादुपायः? कः तत्र परम्परया उपायः? इतीमे विषयाः निरूपणीयाः इत्येतदर्थम् इदं दर्शनं प्रवृत्तम् इति वक्तुं शक्नुमः। अस्मिन् दर्शने प्रधानतः 4 पादाः सन्ति।
तत्र प्रथमः पादः समाधिपादः इति कथ्यते, द्वितीयः पादः साधनपादः इति कथ्यते, तृतीयः पादः विभूतिपादः, चतुर्थश्च कैवल्यपादः इति पादचतुष्टयम्। पादचतुष्टयेऽपि प्रमेयम् अत्यन्तं विस्तृतं निरूपितं। तत्र केचन प्रधानांशाः अस्माभिः अत्र चिन्तनीयाः सन्ति। तत्र चित्तवृत्तिनिरोधेन आरब्धः अयं प्रथमः पादः। अस्मिन् पादे चित्तवृत्तिनिरोधेन किं भविष्यति इत्यादिकम् आरभ्य समाधिः इति एकं विषयम् अवतार्य, सः समाधिः द्विविधः, सम्प्रज्ञातः असम्प्रज्ञातश्च इति भेदं प्रदर्श्य चित्तस्य वृत्तिषु निरुद्धास्वपि तासां वृत्तीनां संस्कारः यावत्पर्यन्तं भवति तावत्पर्यन्तं सम्प्रज्ञातसमाधिः इति, संस्कारोऽपि यदा न भवति तदा असम्प्रज्ञातसमाधिः इति स्थूलतः प्रविभागं कृत्वा तत्र वृत्तिनिरोध एव कथं भवति इति निरूपणार्थम् एवं कश्चित् क्रमः आदृतः अस्ति। तदर्थं वृत्तयः द्विविधाः, क्लिष्टाः अक्लिष्टाश्च इति एकः विभागः। यासां वृत्तीनां क्लेशः अस्ति ताः वृत्तयः क्लिष्टाः। क्लिष्टः आसाम् अस्ति इति क्लिष्टाः। एवम् अक्लिष्टाः तद्भिन्नाः अक्लिष्टाः। तत्र क्लेशाश्च उत्तरे पादे निरूपयिष्यन्ते, अविद्या अस्मिता इत्यादयः क्लेशाः। क्लिष्टाः चित्तवृत्तयः अत्यन्तमेव क्लेशं जनयन्ति। अतः क्लिष्टानां वृत्तीनां प्रथमतः निरोधः कर्तव्यः। क्लिष्टानां वृत्तीनां कथं निरोधः कर्तव्यः इति चेत् क्लिष्टानां वृत्तीनाम् अक्लिष्टाभिः वृत्तिभिः निरोधः कर्तव्यः। अक्लिष्टाः वृत्तयः नाम काः इति चेत् याः गुरुवेदान्तवाक्यादिजन्याः वृत्तयः ताः अक्लिष्टाः। इमाश्च वृत्तयः किं विषयिण्यः? वैराग्यादिविषयिण्यः। अतः एताभिः वृत्तिभिः क्लिष्टानां वृत्तीनां निरोधः कर्तव्यः। परन्तु अक्लिष्टाः अपि वृत्तयः त्रिगुणात्मिकाः एव। त्रिगुणात्मिकाश्चेत् अवश्यं संसारं जनयिष्यन्ति। अतः अक्लिष्टानामपि वृत्तीनां निरोधः कर्तव्यः। अतः निरोधार्थम् आसां वृत्तीनां परिचयः अथवा आसां वृत्तीनां भेदः, स्वरूपम् इत्यादिकं सम्यक् अवगन्तव्यम्। अतः वृत्तयः पुनः विभज्यन्ते। वृत्तयः पञ्चतयः, ताश्च प्रमाण विपर्यय विकल्प निद्रा स्मृतयः इति। प्रमाणवृत्तिः, विपर्ययवृत्तिः, विकल्पवृत्तिः, निद्रावृत्तिः, स्मृतिवृत्तिः इति वृत्तिः पञ्चविधा। क्लिष्टाः अपि अक्लिष्टाः अपि च द्विविधाः अपि वृत्तयः पञ्चविधाः पुनः गणनीयाः। तत्र प्रमाणवृत्तिः, प्रमाणं च प्रत्यक्षम् अनुमानम् आगमः इति त्रितयं सांख्यैः यथा उपदिष्टं तथैव अत्रापि अनुमोदितम् इति गन्तुं शक्यते। सांख्याश्च प्रमाणत्रयवादिनः, अतः एते अपि तदनुयायिनः प्रमाणत्रयवादिनः। प्रत्यक्षम् अनुमानम् आगमः इति प्रमाणत्रयं। तेन प्रमाणत्रयेण जाता वृत्तिः प्रथमा प्रमाणवृत्तिः। अनन्तरं द्वितीया वृत्तिः विकल्पवृत्तिः। विकल्पः नाम मिथ्याज्ञानं, भ्रमः इति वयं स्वारस्येन वक्तुं शक्नुमः। इयं द्वितीया वृत्तिः। तृतीया वृत्तिः विकल्पवृत्तिः। विकल्पवृत्तिरियं योगशास्त्रे एव केवलं व्यवहारपथमायाति इति गन्तुं शक्नुमः।
शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः इति अस्य सूत्रं। केवलं शब्देन अर्थज्ञानं यत्र भवति स च अर्थः यत्र न भवति वस्तु च शून्यात्मकं तत्र या वृत्तिर्भवति सा वृत्तिः विकल्पवृत्तिः इति विकल्पवृत्तेः लक्षणमुक्तं। यथा शशशृङ्गम् इति वृत्तिः केवलं शब्दात् जायते, शशशृङ्गं नाम वस्तु नास्ति, अतः वस्तुशून्या इयं वृत्तिः विकल्पाख्या वृत्तिः। अनन्तरं निद्रावृत्तिः अभावप्रत्ययालम्बना वृत्तिः इति निद्रावृत्तेः एकं लक्षणं कृतम्। इदमपि लक्षणं योगदर्शने एव विशिष्टम् इति अवगन्तुं शक्यते। अन्ये च दार्शनिकाः निद्राम् अन्यथा व्याचक्षते। एते च निद्रा चित्तस्यैव काचित् वृत्तिः इति व्याचक्षते। यतः प्रमाणवृत्तौ वा विपर्ययवृत्तौ वा कश्चित् भावविषयः वर्तते, सः भावविषयः निद्रायां नास्ति, अतः अभावप्रत्ययः अयम्, अतः अभावप्रत्ययालम्बना इयं वृत्तिः इति अस्याः वृत्तौ विभागम् एते कुर्वन्ति। अनन्तरं स्मृतिः इयं च प्रसिद्धा एव वृत्तिः। अनुभूतविषय असम्प्रमोषः स्मृतिः इति स्मृतेः लक्षणं च उक्तम्। अतः इयमपि स्मृतिः एका वृत्तिः इति पञ्चविधाः इमाः वृत्तयः। इमाः वृत्तयः पूर्वोक्तरीत्या क्लिष्टाः अक्लिष्टाश्च कथञ्चिदपि संसारमेव फलं जनयन्ति इति कृत्वा आसां निरोधः कर्तव्यः आपतितः। निरोधश्चेत् कर्तव्यः, तर्हि निरोधः कथं कर्तव्यः इति महान् प्रश्नः। यतः वयं सर्वे भगवद्गीतां सम्यक् जानीमः, तत्र अर्जुनः स्पष्टमेव एवं पप्रच्छ, मनसः निग्रहः कथं भवति? मनश्च निग्रहीतुं न शक्यते। मनः अत्यन्तं चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं। वायोः निग्रहः यथा न भवति तथा मनसः अपि निग्रहः न भवति इति अर्जुनः पृष्टवान्। तदा भगवान् एवमेव उवाच, असंशयं महाबाहो मनो दुर्निग्रहं चलम्। अवश्यं भवता उक्तमस्ति, परन्तु तस्य निग्रहाय साधनद्वयम् अवश्यमस्ति। किं तत्साधनम्? अभ्यासः वैराग्यम्। अभ्यासेन च कौन्तेय वैराग्येण च गृह्यते इति तत्रस्थं वाक्यम्। तच्च योगदर्शने स्पष्टमेव ज्ञायते। अभ्यासवैराग्याभ्यां तन्निरोधः इति। पूर्वोक्तरीत्या क्लिष्टानां वृत्तीनाम् अक्लिष्टाभिः वृत्तिभिः निरोधः कर्तव्यः। अक्लिष्टानां च वृत्तीनाम् अभ्यासेन वैराग्येण च निरोधः कर्तव्यः इति मन्तव्यम्। अथवा वृत्तिसामान्यस्य अभ्यासेन वैराग्येण च निरोधः इति वा अस्तु। तत्र अभ्यासो नाम कः? वैराग्यं नाम किम् इति चेत् तत्र स्थितौ यत्नः अभ्यासः। चित्तस्य चलनं स्वभावः इति इदानीमेव अस्माभिर्ज्ञातं। किञ्च चित्तस्य विभागावसरे क्षिप्तम् इति एकः विभागः कृतः आसीत्। विभागे तस्य विक्षेपः अधिकः इति च गृहीतं। तस्य स्थितं कर्तव्यं। तथा यत्नाधिक्ये क्रियमाणे तस्य अभ्यासेन, तथा यत्नाधिक्याय यः यत्नः क्रियते सः अभ्यासः, तेन अभ्यासेन चित्तं निग्रहीतुं शक्यते इति एकः विषयः। द्वितीयः उपायः दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् इति। वैराग्यम् इति द्वितीयः उपायः। इदं वैराग्यम् अन्येषु दर्शनेषु अत्यन्तं प्रसिद्धमेव वैराग्यं। दृष्टे प्रत्यक्षादिप्रमाणगम्ये विषये, एवम् आनुश्रविके, अनुश्रवो वेदः, आनुश्रविकः वेदगम्यः उपायः अथवा वेदजन्यं फलं स्वर्गादिकं, तत्र वैराग्यं। दृष्टेषु आनुश्रविकेषु च विषयेषु
वितृष्णा, तृष्णाराहित्यं, तत्रापि तृष्णाराहित्यानन्तरं वशीकारः इति तस्य वैराग्यस्य केचन भेदाः अपि कृताः। तत्र वशीकारसंज्ञा वैराग्यम् इति उत्तमं वैराग्यम् इति च एकं निर्णीतम्। तत्र एकः विषयः अस्माभिः दृढं ग्राह्यः अस्ति। चित्तं नाम एका नदी इति मन्तव्यम्। नदी नाम कीदृशी? या सर्वदा वहति। कुत्र वहति? यत्र अपेक्षा अस्ति तत्रापि वहति, यत्र अपेक्षा नास्ति तत्रापि वहेत्। अस्माभिस्तु यत्र अपेक्षा भवति तत्र नदी कथं वाहनीया इति प्रयत्नः क्रियते, कुल्यादिद्वारा वा अन्येन वा मार्गेण। एवं चित्तनदी अपि उभयथापि वहति, कल्याणायापि वहति, पापायापि वहति। यदा कल्याणाय वहति, कल्याणाय वहति नाम यदा सा विवेकाय प्रवर्तते सा कल्याणाय वहति इति वक्तुं शक्नुमः। यदा च संसारविषयेषु प्रवर्तते तदा पापाय अथवा अन्यस्मै प्रयोजनाय वहति इति वक्तुं शक्नुमः। इदानीम् अस्याः चित्तनद्याः पापवहनं निरोद्धव्यं, कल्याणवहनं च सम्पादनीयम्। तथा सम्पादयितुं कः प्रयत्नः कर्तव्यः इति चेत् वैराग्यं दृढं कर्तव्यम्। वैराग्यं चेत् दृढं सम्पाद्यते तर्हि वैराग्येण विषयस्रोतः खिलीक्रियते। अनन्तरं द्वितीयः अस्ति अभ्यासः। अभ्यासः नाम विवेकदर्शनस्य अभ्यासः। तेन विवेकदर्शनाभ्यासेन विवेकस्रोतः उद्घाट्यते। अतः उभयोरपि अपेक्षा अस्ति, वैराग्यस्य एवं अभ्यासस्य। वैराग्येण च पापवहनं निषिध्यते, एवं अभ्यासेन च पुण्यवहनं सम्पाद्यते इति चित्तनद्याः कल्याणसम्पादकत्वम् अस्य साधनद्वयस्य मन्तव्यम्। तत्रापि अभ्यासः अयं विवेकाभ्यासः न कादाचित् कः उपयुज्यते, अपि तु दीर्घकाल नैरन्तर्य सत्कारासेवितः दृढभूमिः भवति इति च एते सूत्रकाराः वदन्ति। दीर्घकालम् अयम् आसेवनीयः, न केवलं कदाचित् निमेषमात्रं वा अथवा आवर्तनीयः न आसेवनीयः अयम्, अपि तु दीर्घकालम् आसेवनीयः अयम् उपायः। एवं निरन्तरम् आसेवनीयः, निरन्तरासेवितः एव अयं दृढो भवति। एवं सत्कारेण आसेवितः एव अयं दृढो भवति। सत्कारासेवितः, सत्काराश्च निर्णीताः ब्रह्मचर्यं, विद्या, श्रद्धा इत्यादयः। तैः सह, तैः सत्कारैः सह अयं सम्पादितः अयम् अभ्यासः दृढो भवति, दृढश्च फलाय कल्पते, अन्यथा च न इत्ययं विषयः अत्र निरूपितः। अतः वैराग्येण अभ्यासेन च, अभ्यासवैराग्याभ्यां सम्पादितः अयं चित्तवृत्तिनिरोधः निःश्रेयसाय भवति इति अत्र निरूपितं प्रधानम्। स च चित्तवृत्तिनिरोधः द्विविधः अत्र विभक्तः, सम्प्रज्ञातसमाधिः असम्प्रज्ञातसमाधिः इति। पूर्वोक्तया रीत्या सम्प्रज्ञातसमाधिर्नाम यत्र विषयस्य लेशः संस्कारात्मना भवति सः सम्प्रज्ञातसमाधिः, यस्य च समाधेः विषयः एव न भवति सः असम्प्रज्ञातसमाधिः इति विभागः अस्ति। तस्मिन् विभागे इदानीं वयं न गच्छामः। तत्र विशिष्य ऋतंभरा प्रज्ञा इत्यादयः बहवः विषयाः सन्ति, तेष्वपि वयं न गच्छामः। अस्य दर्शनस्य अपरः एकः विशेषः अस्ति। पूर्वं दर्शनेषु द्वन्द्वविभागः इव कश्चित् अस्माभिराख्यातः आसीत्। तेषु द्वन्द्वविभागेषु सांख्ययोगौ एकं द्वन्द्वम् इति अस्माभिश्चिन्तितम्।
साङ्ख्ययोगयोः अयं विशेषः अस्ति। यद्यपि साङ्ख्यैः उक्ताः पदार्थाः एतैः योगिभिः स्वीक्रियन्ते, परन्तु तैः अनुक्ताः अपि पदार्थाः स्वीक्रियन्ते, अथवा तद्विरुद्धः अपि अर्थः कश्चित् स्वीक्रियते। यथा ईश्वरः इति साङ्ख्यैः नैव अङ्गीकृतः, तस्मिन् विषये महती चर्चा अपि न कृता, परन्तु योगिनः अवश्यम् ईश्वरं स्वीकुर्वन्ति। अत एव एतेषां सेश्वरसाङ्ख्याः इत्यपि अपरं नाम व्यवह्रियमाणं दृश्यते। एते च ईश्वरम् एतदर्थं स्वीकुर्वन्ति, अथवा एवं रूपं स्वीकुर्वन्ति। चेतनः कर्ता भोक्ता वा कश्चित् अस्ति, कर्ता भोक्ता चेतनः कश्चित् अस्ति इति वयम् अवश्यम् अङ्गीकुर्मः। यतः एतं विना, एतादृशं चेतनं विना, कर्तारं भोक्तारं विना इदं दर्शनम् इति वा अथवा तत्त्वज्ञानाय प्रयासः इति वा आरब्धुमेव न शक्यते। अतः चेतनः कश्चित् अस्ति। स च चेतनः कः इति चेत् भोक्तैव केवलं कर्ता न भवति इति साङ्ख्यैः निरूपितं। स च बहुविधः अथवा पुरुषाः बहवः सन्ति इति च निरूपितम्। अत्र च पुरुषाः क्लेशवन्तः इति निरूप्यन्ते। प्रथमतः येषां क्लेशः अस्ति ते पुरुषाः, येषां च सः यस्य च वा यस्य सः क्लेशः नास्ति सः अस्मात् भिन्नः, भोक्तुः भिन्नः। क्लेशस्तु अस्मदादीनां सर्वेषाम् अस्ति। कस्य नास्ति क्लेशः इति चेत् ईश्वरस्य नास्ति क्लेशः इति वदन्ति इमे। अत एव सूत्रमिदमस्ति, क्लेश कर्म विपाक आशयैः अपरामृष्टः पुरुषविशेषः ईश्वरः इति। क्लेशाः वा अथवा कर्म विपाकः वा आशयो वा इति इत्यादयः पदार्थाः सन्ति। क्लेशाः कथं भवन्ति? कृतेन कर्मणा भवन्ति अथवा कृतैः कर्मभिः भवन्ति। अतः क्लेशैर्वा कर्मविपाकैर्वा अपरामृष्टः असंस्पृष्टः पुरुषः अयम् ईश्वरो नाम। ईश्वरः अङ्गीकृतः इति साधु, साङ्ख्यैः अनुक्तः अयम् ईश्वरः अङ्गीकृतः, परन्तु अयं दर्शनान्तरे उक्तः जगत्कारणं वा न वा इति तु न स्पृष्टः। केवलं कश्चित् ईश्वरः अवश्यमस्ति इति केवलम् उक्तम्। स चायं सर्वज्ञः इति परम् अङ्गीकृतम्। कीदृशः सर्वज्ञः? निरतिशयसर्वज्ञः। निरतिशयः सर्वज्ञः नाम तस्य सर्वज्ञता निरतिशयिता वर्तते। निरतिशयं सर्वज्ञबीजं तत्र वर्तते इति अवश्यं वदन्ति मे। सर्वज्ञत्वञ्च सर्वकारणत्वार्थम् इति दर्शनान्तरीयाः वदन्ति, तदेते न स्पृशन्ति। अपि तु सर्वज्ञः कश्चित् ईश्वरः अस्ति। भवतु सर्वज्ञः सः ईश्वरः अस्ति। तेन किम् इति चेत् सः पूर्वेषामपि गुरुः कालेन अनवच्छेदात् इति अपरं सूत्रम्। सः सर्वेषां गुरुः। कुतः? सः अनादिः अनन्तश्च, अतः तस्य कालपरिच्छेदो नास्ति। अतः काल अपरिच्छिन्नः सः पूर्वेषामपि गुरुः इति तस्य अपरम् एकं स्वरूपम् उक्तम्। भवतु तेन किम् इति चेत् इतोपि अग्रे उक्तं, तस्य वाचकः प्रणवः। तस्य ईश्वरस्य वाचकः प्रणवः भवति। प्रणवः इति ओङ्कारः उच्यते। सः तेन ईश्वरवाचकेन प्रणवेन यः तस्य प्रणिधानविशेषः क्रियते, तदर्थ भावनाया क्रियते, तया भावनया किञ्चित् फलं भवति। ईश्वरप्रणिधानात् अत्र परम्परया सर्वं भविष्यति इति निरूपयन्ति मे।
अतः ईश्वरप्रणिधानात् फलं भवति इति निरूपयितुम् ईश्वरः प्रथमं निरूपणीयः इति कारणेन एते ईश्वरं निरूपयन्ति। ईश्वरवाचकेन प्रणवेन उपासितः ईश्वरः फलाय कल्पते। कीदृशाय फलाय कल्पते इति चेत् परम्परया समाधिपर्यन्तं फलाय कल्पते इति निरूपयन्ति। तस्य बोधकमिदं सूत्रमस्ति, ततः प्रत्यक्चेतनाधिगमः अन्तरायाभावश्च इति। ईश्वरस्य प्रणिधानेन प्रत्यक्चेतनायाः अवगतिर्भवति, चैतन्यस्य अवगमो भवति, द्रष्टुः स्वरूपे अवस्थानं नाम लभ्यते। किञ्च अवान्तरं फलम् एकमस्ति, अन्तरायाभावश्च इति। अन्तरायाभावः व्याध्यादयः केचन अन्तरायाः योगान्तरायाः उक्ताः, तेषाम् अन्तरायाणाम् अभावः भवति। ईश्वरस्य प्रणिधानेन अन्तरायाभावः एवं प्रत्यक्चेतनाधिगमः, अन्ततो गत्वा परिपूर्णं फलं लभ्यते इत्येतदर्थम् ईश्वरः नाम अत्र अङ्गीकृतः। परन्तु अस्माभिः अत्यन्तं जागरूकैर्भवितव्यं। केवलम् एकं दर्शनम् अथवा पुस्तकं दृष्ट्वा वयं प्रणवेन ईश्वरस्य उपासनं कुर्मः इति कदाचिदपि नारम्भणीयम्। योगदर्शनं यावत् ज्ञातव्यं तावत् ज्ञातुं शक्यते सुखेन, परन्तु अनुष्ठाने गुरोः महती अपेक्षा अस्ति। गुरूपदेशः अपेक्षितः। गुरूपदेशं विना योगे अग्रे किञ्चिदपि गन्तुं न शक्यते। अतः गुरुवनुग्रहार्थं प्रथमतः यत्नः कर्तव्यः इति मम सम्पूर्णः विश्वासः अस्ति। तत्र श्रोतारः भ्रान्ताः मा भवेयुः इति अहं प्रार्थयामि। प्रणवः यथेष्टं विनियोक्तुं न शक्यते। प्रणवः यथेष्टविनियोगाय नास्ति। तत्र गुरूपदेशः इति बहवः नियमाः सन्ति। तत्र आश्रमनियमाः अपि च बहवः सन्ति। ते सर्वे गुरुमुखादेव अस्माभिः ज्ञातव्याः। गुरूपदेशं गुरुवनुग्रहं विना यथेष्टं स्वातन्त्र्यं प्रणवोपासने अस्माकं न भवेदिति अस्माकम् एकः प्रयत्नः भवतु। एवं ईश्वरः निरूपितः, एवं अन्ये च बहवः विषयाः निरूपिताः, सम्प्रज्ञातसमाधिः असम्प्रज्ञातसमाधिः इत्यादयः विषयाः अत्र प्रथमे पादे निरूपिताः। द्वितीयः पादः अस्ति साधनपादः। पूर्वम् अस्माभिस्तु केवलं समाधिर्नाम कः इत्येव प्रधानतः दर्शनं कृतम्। अस्मिन् पादे द्वितीये पादे एतदर्थम् अपेक्षितानि कानिचन साधनानि अत्र निर्णीयन्ते। तानि च साधनानि यस्मादत्र निरूपितानि तस्मात् अयं पादः साधनपादः इति व्यपदिश्यते। अत्र साधनानि बहूनि निर्णीतानि। तत्र तपस्वाध्याय ईश्वरप्रणिधानानि क्रियायोगः इति प्रारम्भः कृतः। तपः, स्वाध्यायः, ईश्वरप्रणिधानं। तत्र पुनः पुनः एकैकस्य तपसः किं फलं, स्वाध्यायस्य किं फलं, ईश्वरप्रणिधानस्य किं फलं, तपो नाम किं, स्वाध्यायो नाम कः, ईश्वरप्रणिधानं नाम किम् इति अवश्यं निरूपयिष्यते। ईश्वरप्रणिधानं नाम प्रायः अस्माभिरवगतम्, ईश्वरवाचकेन प्रणवेन ईश्वरस्य अर्थतया ध्यानम् इति सामान्यार्थः। सः तथैव अस्ति। एवं विशेषार्थोऽपि च अग्रे निरूपयिष्यते। इमे किमर्थम्, इमे उपायाः किमर्थम् उपदिश्यन्ते इति प्रारम्भे क्लेशतनूकरणार्थाः इमे, क्लेशानां सूक्ष्मीकरणार्थाः, क्लेशनिवारणार्थाः इमे उपदिश्यन्ते इति आरब्धम्। क्लेशतनूकरणं नाम क्लेशाः नाम कियन्तः सन्ति, के वा क्लेशाः इति सन्देहे। तत्र क्लेशाः प्रधानाः पञ्चधा गणिताः: अविद्या, अस्मिता, रागः, द्वेषः, अभिनिवेशः इति पञ्चधा अयं क्लेशः। अविद्या
अविद्या नाम दर्शनान्तरे प्रसिद्धा अविद्या इयं न स्यात्, अपि तु भ्रमस्थानाभिषिक्ता काचिद् अविद्या। अनित्ये नित्यदृष्टिः, नित्ये अनित्यदृष्टिः, अशुचौ शुचिदृष्टिः, शुचिनि अशुचिदृष्टिः इति मिथ्याज्ञानमेव अत्र अविद्याशब्देन अभिलपितम् इति ज्ञातुं शक्यते। अस्मिता द्वितीया, रागः अस्माकं प्रसिद्धः, द्वेषोऽपि प्रसिद्धः, अभिनिवेशः अभिमानः शरीरादिषु आत्मबुद्धिः इति यः प्रसिद्धः स एव। अत्र अस्मिन् पादे अयम् अपरः मुख्यः विषयः निरूपितः अस्ति, अत्यन्तम् अपेक्षितः। कथं नाम वैराग्यं भवेत्? वैराग्यं कुतो भवति? यावता सर्वं रागहेतुकमेव दृश्यते, अथवा सर्वत्र रागायैव हेतुः दृश्यते, वैराग्याय कः हेतुः इति एकः प्रधानः प्रश्नः अस्ति। किमर्थं वैराग्यं सम्पादनीयम्? केचिदेवं वदेयुः, दुःखमस्ति, अतः दुःखविषयात् अस्माभिः विरक्तैर्भवितव्यम् इति। परन्तु दुःखविषयात् विरक्तिः किमर्था? दुःखमस्ति चेत् परिहर्तव्यं, परिहाराय यत्नः कर्तव्यः। प्रसिद्धः आभाणकः अस्ति, न हि मृगाः सन्ति इति शालयो नोप्यन्ते, भिक्षुकाः सन्ति इति वा स्थाल्यो नाधिश्रीयन्ते इति। मृगाः आगत्य भक्षयिष्यन्ति इति कृषिरेव न क्रियते वा? भिक्षुकाः आगत्य सर्वं ग्रहीष्यन्ति इति कारणेन पाक एव न क्रियते वा? दुःखं यावत् सम्भवं परिहर्तव्यं, परिहृत्य सुखमेव अनुभोक्तव्यं। तत्र किमर्थं दुःखविषयेषु अस्माकं वैराग्यं? दुःखविषयात् निर्मोकः किमर्थः? मास्तु, राग एव भवतु इति तदुपरि केषाञ्चित् प्रश्नः। तस्य स्थिरं दृढञ्च उत्तरम् अत्र समीचीनं लक्ष्यते। यत् अथवा यः विषयः दुःखं विनिर्मुच्य विविच्य द्रष्टुं शक्यते, सः विषयः कदाचित् रागविषयः भवेत् भवतां न्यायानुसारं। परन्तु यस्मात् दुःखस्य निर्मोकः एव न भवति, दुःखस्य विगमः एव न भवति, अथवा दुःखस्वरूपमेव भवति, तस्मिंश्च रागः न समीचीनः। कुत एवं? सर्वं तथा तादृशेन दुःखेन सर्वमेव संलग्नम् इति कथं निर्णयः भवताम् इति प्रश्ने एते वदन्ति, परिणाम ताप संस्कार दुःखैः गुणवृत्तिविरोधाच्च सर्वं दुःखविवेकिनः इति। परिणामतः सर्वं दुःखं, परिणामतः सर्वं दुःखम् इत्यस्य द्वेधा व्याख्यानं कर्तुं शक्नुमः। इदं रजोगुणस्य परिणामरूपं सर्वं वस्तु इति कारणेन परिणामतः सर्वं दुःखम्। अथवा सुखे प्रारब्धं दुःखे एव परिणतं भवति इति कारणेन वा परिणामतः सर्वं दुःखम्। यथा एकं मधुरं बहुधा भुक्तं दुःखमेव जनयेत्, न तु सुखम्। अहं तु अत्यधिकं भुक्तम् इत्यस्मिन् विषये वदामि। एवं तापः, तापः इति एकः स्वभावः विषयाणां। यतः त्रिगुणात्मकः सर्वोऽपि विषयः इति कृत्वा तापः अवश्यम् एकैकस्य विषयस्यापि भवति। अतः तापेनापि सर्वमेव दुःखं। तपति एतस्य विषये कठोपनिषदि एकः उत्तमः उपदेशः अस्ति। श्वोभावाः मर्त्यस्य यदन्तकैतत्
सर्वेन्द्रियाणां जरयन्ति तेजः। यदा विषयाः अनुभूयन्ते तदा इन्द्रियाणां तेजः जरयन्ति, तापमेव जनयन्ति। इन्द्रियाणां शक्तिं जरयन्ति, तापं जनयन्ति इति। अतः अवश्यं तापात् सर्वं दुःखम्। एवं संस्कारः एवमस्ति। संस्कारोऽपि दुःखमेव जनयति। एकस्य कस्यचित् पुरुषस्य एकस्मिन् विषये संस्कारः अस्ति, तस्य तथाविधमेव वस्तु सुखं जनयति, अन्यथा भूतं वस्तु सुखं न जनयिष्यति। अथवा मनुष्याणां यत् सुखहेतुः सः अन्येषां पशूनां सुखहेतुर्नास्ति। कुतः नास्ति? तथाविधेन संस्कारेण ते अन्ये पशवः न विशिष्टाः भवन्ति। अतः संस्कारेणापि सर्वं दुःखं जनानां। संस्कारस्य किञ्चिदप्यन्यथा भवति यदि, तर्हि दुःखमेव जनयति, न तु सुखं जनयिष्यति। किञ्च गुणवृत्तिविरोधाच्च। चलं गुणवृत्तम् इति न्यायः साङ्ख्यैर्व्युत्पादितः। अतः गुणवृत्तिः सर्वदा विरुद्धा एव भवति। विरुद्धानां गुणानां सर्वदा वृत्तिरुद्भवति इति कृत्वा अवश्यं रजोगुणस्यापि तत्र सम्बन्धोऽस्ति। अतः रजोगुणस्य फलं दुःखम् अवश्यं भवति। कथञ्चिदपि दुःखात् निर्मोको न भवति। सर्वमेव दुःखं विवेकिनः। यस्माच्च सर्वं दुःखं, दुःखेन अत्यन्तं सन्निकृष्टं, दुःखेन अत्यन्तं सम्बद्धं, तस्मात् दुःखं विनिर्मुच्य, दुःखं पृथक्कृत्य सुखं केवलम् अनुभोक्तुं न शक्यते। यथा अन्ने केचन कण्टकाः पतिताः। कण्टकाः पृथक् कर्तुं शक्यन्ते, अन्नञ्च भोक्तुं शक्यते, भोज्यञ्च भोक्तुं शक्यते। परन्तु मधुविषसम्पृक्तम् अन्नं निपुणेनापि विषं पृथक् कृत्य अन्नमात्रं भोक्तुं न शक्यते। यदा अन्नं मधुना विषेण च सम्पृक्तं, तदा मधुना सम्पृक्तम् इति कारणेन प्रीतिहेतुः भवति, विषेण सम्पृक्तम् इति कारणेन दुःखहेतुः अथवा वैराग्यविषयः भवति। इदानीं प्रश्नः अस्माभिः कर्तव्यः, किं मधुना सम्पृक्तम् इति तत्र रागो भवतु, किं वा विषेण अनर्थकारिणा सम्पृक्तम् इति तत्र वैराग्यं भवतु इति। तत्र सर्वेषां नः समाधानम् इदमेव अस्ति यत् मधु विषात् पृथक् कृत्य अन्नेन सह संयुज्य प्रकृते अस्मिन् स्थले भोक्तुं न शक्यते। अतः मधुविषसम्पृक्तमन्नं विषसम्पृक्तमेव। विषसम्पृक्तत्वात् वैराग्यहेतुरेव तत्। वैराग्यस्यैव विषयः भवितुमर्हति, न तु रागस्य। यद्यपि मधु अस्ति, तद्वत् सुखेन दुःखेन सम्पृक्तमपि सर्वं वस्तु दुःखेन यस्मात् सम्पृक्तं, दुःखञ्च असह्यं यस्मात्, तस्मात् अत्र मधुविषसम्पृक्तम् अन्नम् इव अत्र विषयः वैराग्यस्यैव विषयो भवति, न तु रागस्य विषयः इति। सर्वं दुःखं विवेकिनः। एवं विवेकः कर्तव्यः, विवेकस्य च अभ्यासः कर्तव्यः। तेन अभ्यासेन अवश्यं भविष्यति, वैराग्यं सम्पाद्यते। वैराग्यपूर्वकञ्च मनोनिरोधः, चित्तनिरोधः कर्तुं शक्यते इति अयं विषयः निरूपितः। एवम् अन्ये बहवः विषयाः अस्मिन् पादे निरूप्यमाणाः सन्ति। अनन्तरम् अत्र सर्वेषां प्रसिद्धः अयं विषयः अस्ति, यमः नियमः अथवा यमाः नियमाः, आसनं, प्राणायामः, प्रत्याहारः, धारणा, ध्यानं, समाधिः इति 8 अङ्गानि योगस्य इत्ययं विषयः सर्वेषां प्रसिद्धः एव अस्ति। तस्मिन् प्रसिद्धे विषये अत्र यमाः निरूपिताः सम्यक्। यमाः
अनन्तरम् आसनं नाम किं, स्थिरसुखमासनं, प्राणायामो नाम कः, प्रत्याहारो नाम कः इत्यादयः, प्राणायाम प्रत्याहारः नाम कः इति पञ्चविषयाः अत्र निरूपिताः पादे। तत्र अहिंसादयः, अहिंसा, अस्तेयं, ब्रह्मचर्यम् इत्यादयः यमाः, एवं शौचं, सत्यं, सन्तोषः इत्यादयः नियमाः अत्र प्रसिद्धाः। सुलभं वक्तुं शक्यते चेत् ये न कर्तव्याः इति उपदिश्यन्ते तेषाम् अकरणं यमः, ये कर्तव्याः इति उपदिश्यन्ते तेषां करणं नियमः इति स्थूलः प्रभेदः कर्तुं शक्यते। ते सर्वे अत्यन्तं विस्तरशः निरूपिताः। एकैकस्य साधनस्य अहिंसायाः प्रतिष्ठायां किं फलम्, एवम् अस्तेयस्य प्रतिष्ठायां किं फलम्, अनन्तरं सत्यस्य प्रतिष्ठायां किं फलं भविष्यति इत्यादयः फलविशेषाः अपि अत्र सम्यक् निरूपिताः। एवं प्रत्याहारपर्यन्तम् अस्मिन् पादे निरूपितं। तदनन्तरं तृतीये पादे धारणाप्रभृतिविषयाः निरूपिताः। एतेषु अष्टसु योगाङ्गेषु धारणाप्रभृतयः विषयाः तृतीये पादे निरूपिताः। तृतीयश्च पादः विभूतिपादः इति अस्माभिः पूर्वमेव निर्णीतः आसीत्। तत्र समाधौ अथवा चित्तवृत्तिनिरोधे प्रयत्नः कर्तव्यः इति उपदेशः एतावत्पर्यन्तं चलन् आसीत्। किमर्थं चित्तवृत्तेर्निरोधः कर्तव्यः? चित्तवृत्तिरेव अस्माकं पर्याप्ता। चित्तवृत्त्या यत् फलं लभ्यते तेनैव फलेन वयं सन्तुष्टाः, यतः भवन्तः अपि सन्तोषम् एकम् उपायम् अवोचुः। अतः तेनैव वयं सन्तुष्टाः इति केषाञ्चित् मतिः भवेत्, तेन सन्तोषो मा भूत्, ततोपि अधिकं फलं किञ्चिदस्ति। चित्तवृत्तिनिरोधस्य तदुपायानां तत्साधनानां वा फलम् अस्ति। तत् फलं भवद्भिः विषयैः यत् फलम् अनुभूयते तदपेक्षया उत्कृष्टम् इत्ययं विषयः अत्र निरूपणीयः इत्येतदर्थं विभूतयः काश्चन अत्र उपदिष्टाः। ताः विभूतयः तत्र योगशास्त्रे अत्यन्तं प्रसिद्धाः अवान्तराणि फलानि इति अस्माभिः गन्तुं शक्यते। कानिचित् अत्र अवान्तराणि योगफलानि उक्तानि। तानि योगफलानि आदाय प्ररोचनं प्राप्य पुरुषः चित्तवृत्तिनिरोधे प्रवर्तेत इति अस्य अभिप्रायः। यदि साधनानाम् उपायानां वा तर्हि उपेयस्य अथवा फलस्य चित्तवृत्तिनिरोधस्य फलं कियत् नाम स्यात् इत्यभिप्रायेण पुरुषः चित्तवृत्तिनिरोधार्थं प्रयत्नं कुर्यात् इत्यभिप्रायेण विभूतयः काश्चित् निर्दिष्टाः। चतुर्थस्तु पादः अस्ति कैवल्यपादः। कैवल्यपादे प्रधानः कश्चित् विषयः निरूपितः अस्ति। प्रधानाः सर्वे एव स्वस्वविषयेषु प्रधानाः विषयाः, परन्तु दर्शनस्य आरम्भाय, उपदेशस्य आरम्भाय कश्चित् प्रधानः विषयः अपेक्षितः। सः प्रधानः विषयः अवश्यमेव आत्मा भवति। सः आत्मा कीदृशः, तस्य कीदृशं चित्तम्, अस्य चित्तस्य कीदृशः स्वभावः, तस्य निरोधाय यत्नः एतावता यः कृतः तस्य फलं कीदृशम् इत्येवं रीत्या केचन विषयाः चतुर्थे पादे निरूपिताः। चित्तेन उपभोग्यं वस्तु, तस्य उपभोक्ता इति त्रिविधं भेदं प्रकल्प्य सः उपभोक्ता आत्मा अस्मिन् लोकेऽपि भवति परस्मिन् लोकेऽपि भवति। तस्मात् परो लोको नाम कश्चिदस्ति, तस्य परलोकी आत्मा, परलोकवान् अयम् आत्मा अस्ति। सः आत्मा अस्माभिर्ज्ञातव्यः। सः आत्मा ज्ञायते चेदेव इदं दर्शनम् इति कर्तुं शक्यते इति अयं केचन विषयः अयं कश्चित् विषयः अत्र निरूपितः।
विषयाः निरूपिताः, प्रत्ययावृत्तिः, सिद्धयः कथं कथं भवन्ति इत्यादयः विषयाः, अणिमा इत्यादयः विषयाः, बहवः विषयाः निरूपिताः। इमे सर्वे प्रासङ्गिकाः। प्रधानस्तु विषयः अस्ति आत्मा। सः आत्मा अत्र निरूपितः। यद्यपि एतेषां योगिनाम् आत्मनः विषये तथा अभिनिवेशः न लक्ष्यते। कुतः? तत्त्वदर्शनस्य अभ्युपायः योगः एव अत्र दर्शने निरूपणीयः इति अस्माभिः एतावतापि स्पष्टम् अवगतम्। तथापि आरम्भाय आत्मा निरूपितः। यद्यपि योगदर्शनम् इति अस्माभिः उच्यते, दर्शनं नाम तत्त्वज्ञानम् एव, परन्तु अस्माभिः एतावता निर्णीतस्तु चित्तवृत्तिनिरोधः एव। तस्य चित्तवृत्तिनिरोधस्य उपायत्वेन कश्चिद्विवेको वा अन्यो वा अस्माभिः ज्ञानविशेषः परिकल्पितः, परन्तु प्रधानस्तु चित्तवृत्तिनिरोधः। चित्तवृत्तिनिरोधश्चेत् तेन निःश्रेयसं परिपूर्णं न भवति इति अन्ये दार्शनिकाः मन्यन्ते। चित्तवृत्तिनिरोधः तत्र एकः उपायभूतः भवेत्। चित्तं तथा निरोद्धुं न शक्यते। यावत्पर्यन्तं सम्यग्ज्ञानं न भवति, यावत्पर्यन्तं तत्त्वज्ञानं न भवति, तावत्पर्यन्तं निरोद्धुं न शक्यते इति सर्वेपि दार्शनिकाः मन्यन्ते। अतः तस्मिन् विषये केवलं सम्यक् दर्शनस्यापि स्पर्शनार्थं केवलं स्पर्शः कर्तव्यः इति अत्र उपन्यस्तः। सम्यक् दर्शनविषये एतेषां तात्पर्यं बहु नोपलभ्यते। यतः योगवासिष्ठे एकः विषयः प्रधानः अस्ति। द्वौ क्रमौ चित्तनाशस्य योगो ज्ञानञ्च राघव, योगस्तद्वृत्तिरोधो हि ज्ञानं सम्यगवेक्षणम् इति। चित्तनाशस्य द्वौ क्रमौ स्तः, योगः ज्ञानम् इति। तत्र योगः नाम चित्तवृत्तेर्निरोधः, चित्तनाशः नाम पूर्वोक्तरीत्या चित्तं नाम सर्वानर्थबीजं, तस्य नाशः, अनर्थस्य नाशः कर्तव्यः। नाशः स्वकारणे प्रधाने प्रलयः इति वा भवतु, सांख्यदर्शनरीत्या वा एतद्दर्शनरीत्या वा अन्यथा वा भवतु, यः कश्चित् भवतु, सः द्विधा कर्तुं शक्यते। एकः वृत्तिनिरोधः, अपरः तत्त्वज्ञानं। वृत्तिनिरोधः वा कर्तुं शक्यते, तत्त्वज्ञानं वा सम्पादयितुं शक्यते। योगः तद्वृत्तिरोधः, चित्तस्य वृत्तिनिरोधः कर्तव्यः। ज्ञानं नाम सम्यग्ज्ञानं सम्पादनीयम्। अनयोर्मध्ये किं प्रशस्यतरं साधनम् इति जिज्ञासायां सम्यग्ज्ञानम् इत्यत्र सन्देहः एव नास्ति। योगः इति केवलं तदुपायभूतम् इति अन्ये बहवः मन्यन्ते, प्रामाणिकाः एव बहवः मन्यन्ते। केचित्तु योगमार्गोऽपि अस्ति, सः अनुकल्पः, सः प्रधानकल्पः नास्ति, अपि तु साङ्ख्यमार्गः समीचीनज्ञानमार्गः एव प्रधानमार्गः इति बहवः मन्यन्ते। तेषामपि प्रामाणिकता अस्ति। अतः योगदर्शनस्य प्रधानः प्रमेयः यः चित्तवृत्तिनिरोधः, सः एकस्मिन् पक्षे अवश्यमेव चित्तनाशं नाम सर्वानर्थस्य नाशं जनयेत्, अवश्यं सम्पादयेत् इति वयं ज्ञातुं शक्नुमः। अत एव अस्य चतुर्थपादस्य समाप्तौ भगवता पतञ्जलिना पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं, स्वरूपप्रतिष्ठा वा चितिशक्तिः इति अन्तिमं सूत्रं कृतम्। पुरुषस्य भोगापवर्गौ करोति प्रधानम् इति सांख्यैः उपदिष्टम् इह स्मर्तव्यम्। गुणाः पुरुषस्य भोगम् अपवर्गञ्च कुर्वन्ति। गुणाः सत्त्वरजस्तमो गुणाः पुरुषस्य भोगम् अपवर्गञ्च कुर्वन्ति इति प्रसिद्धं, सांख्यप्रसिद्धम्। यदा च अपवर्गो जातः, चित्तवृत्तिनिरोधो वा जातः, तदा
पुरुषार्थशून्याः भवन्ति गुणाः। इतः परं कर्तव्यः पुरुषार्थः नास्ति। कुतः? भोगस्य प्रसक्तिर्नास्ति, अपवर्गश्च कृत एव। अतः पुरुषार्थशून्यानाम् एतेषां गुणानां प्रतिप्रसवः प्रधाने प्रलयः। प्रतिप्रसवः इदमेव कैवल्यं। कैवल्यं नाम सांख्यदर्शनवत् केवलं गुणानां स्वकारणे लयः। चितिशक्तिः, पुरुषस्य या चितिशक्तिः सा स्वरूपप्रतिष्ठा भवेत्। तस्याः विक्षेपकारणाभावात् विषयाभावात् स्वरूपप्रतिष्ठा भवेत् इति इदमेव कैवल्यम् इति अत्र निरूपितम्। इदं च अत्र निपुणतरं न व्याख्यातव्यं, यतः सांख्यदर्शने एव प्रकृतिपुरुष अन्यताख्यातिः, प्रकृतेः प्रधानस्य पुरुषस्य च अन्यताख्यातिः भेददर्शनमेव मोक्षसाधनं। तेन भेददर्शनेन प्रकृतिपुरुषसंयोगस्य वियोगो भवति, तेन वियोगेन अनर्थात् निवृत्तिर्भवति इति उपदिष्टं। तत् प्रायः अत्र संकीर्णम् इति ज्ञातुं शक्यते। यतः पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यम्। इतः परं प्रधानावस्था तथैव अस्ति, गुणाः फलकारिणः न सन्ति, अथ च पुरुषस्य चितिशक्तिः या सा स्वरूपप्रतिष्ठा अस्ति इत्ययं विषयः अत्र उपसंहृतः अस्ति। उपसंहारेपि एवमेव अस्ति। अतः इदं दर्शनं कैवल्येन प्रारभ्य कैवल्ये एव समाप्तिं करोति। समाधौ अथवा चित्तवृत्तिनिरोधेन प्रारभ्य चित्तवृत्तिनिरोधस्य यत् फलम् अथवा चित्तवृत्तिनिरोधे जाते यत् अनुनिष्पद्यते तस्य फलस्य वा प्रदर्शनेन अत्र समाप्तिं करोति इति कृत्वा उपक्रमोपसंहारयोः एकरूपता अस्ति इति कारणेन इदं दर्शनं प्रधानतः चित्तवृत्तिनिरोधमभिलक्ष्य चित्तवृत्तिनिरोधार्थं यो यः उपायगणः अस्माभिः सम्पाद्यः तम् उपायगणं सम्पादयितुं प्रयत्नं करोति इति अत्र स्पष्टं ज्ञातुं शक्यते। तत्र दर्शनान्तरेषु अस्य योगदर्शनस्य विषये साधनविषये प्रामाण्यबुद्धिरस्ति। तत्त्वदर्शनाभ्युपायः योगः यः प्रोक्तः यश्च श्रुतिसिद्धः प्रदर्श्यते सः अवश्यमेव अङ्गीक्रियते। केवलं यत् तत्त्वम् एभिः प्रदर्शितं तत् तत्त्वं दर्शनान्तरैर्नाङ्गीक्रियते। तत्त्वदर्शनाभ्युपायः अयं योगः अवश्यम् अङ्गीक्रियते। यत् तत्त्वं तत् सर्वैरन्यैर्दार्शनिकैर्नाङ्गीक्रियते। तत्त्वस्य विषयं परित्यज्य अन्यत्र विषये योगिनाम् अन्येषां च विरोध एव नास्ति इति एतेषां कश्चित् अतिशयितः विशेषः अस्माभिः लक्षयितुं शक्यते। अन्येषां सर्वेषामपि योगदर्शनप्रमेयाः बहवः प्रमेयाः अवश्यम् उपयुक्ताः सन्ति। अस्माकं लौकिके जीवने अपि योगदर्शनस्य प्रमेयाः अवश्यमेव सन्तोषादयः वा अथवा वैराग्यादयः। वैराग्यं सर्वतो विषयेषु वैराग्यम् इति न, अनपेक्षितेषु विषयेषु वैराग्यम् इति यदि अस्माभिः सङ्कोचः क्रियते तस्य अत्यन्तं महान् उपयोगः अस्माकमस्ति। एवम् अहिंसायाः सत्यस्य अस्तेयस्य ब्रह्मचर्यस्य च इति बहूनाम् उपायानाम् अस्माकम् उपयोगः लौकिकजीवने अपि अस्ति। अतः एतादृशं दर्शनम् अवश्यमेव सर्वैरस्माभिः सम्यक् परिशीलनीयं। यथासम्भवं गुरूपदेशं प्राप्य तत्र विशिष्टाः उपायाः अपि अस्माभिः धर्तव्याः। तादृशः बलविशेषः, तादृशः अनुग्रहविशेषः परमेश्वरेण अस्मासु सर्वेषु क्रियताम् इति सम्प्रार्थ्य अहं विरमामि विस्तरात्।